नमस्कारः मित्राणि ह्यस्तनदिने वयं दोण्डोपन्ताय पूर्वजन्मस्य स्मरणम् अभवत् इति ज्ञातवन्तः। अग्रे ज्ञास्यामः। सः पूर्वजन्मे एकः वृषभः भूत्वा मध्वाचार्यस्य समीपे आसीत्। पर्यटनकाले मध्वाचार्याणां ग्रन्थान् तस्य वृषभस्य उपरि एव स्थापयित्वा वहन्ति स्म। सः वृषभः प्रतिदिनं मध्वाचार्याणां समीपे एव उपविश्य तेषां पाठप्रवचनं शृणोति स्म। एकदा एकः शिष्यः भवतां ग्रन्थानां व्याख्यानं कः करोति इति मध्वाचार्याणां पृच्छति। तदा व्याख्यास्यत्येष गोराट् इति मध्वाचार्येण उत्तरं दीयते। एतत् सर्वं स्मरणं भूत्वा दोण्डोपन्तः गृहस्थाश्रमं त्यक्त्वा अक्षोभ्यतीर्थानां शिष्यः भूत्वा सन्न्यासदीक्षां स्वीकरोति। जयतीर्थयतिः भवति। मध्वाचार्येण विरचितमहाभाष्यग्रन्थम् अध्ययनं कर्तुं जयतीर्थयतिवर्येण विरचिततत्त्वप्रकाशिका इति टीकाग्रन्थः अस्माकं कृते साहाय्यं करोति। टीका इत्युक्ते व्याख्यानम् इति अर्थः। अतः एव जयतीर्थयतिवर्येण्यः टीकाचार्यः इति प्रसिद्धः। 88+1300तमे वर्षे जयतीर्थयतीनाम् अवतारः समाप्तः। तेषां वृन्दावनः कर्नाटकस्य कलबुर्गीमण्डले कागिनीनद्याः तीरे मलकेडग्रामे अस्ति। कर्नाटकस्य यादगिरीमण्डले यरगोळग्रामे स्थितानाम् एतस्यां गुहायाम् एव उपविश्य जयतीर्थयतिवर्याः ग्रन्थान् विरचितवन्तः। पुनः नूतनविषयं स्वीकृत्य आगमिष्यामि। तावत्पर्यन्तं नमस्कारः। पुनर्मिलामः। जयतु संस्कृतं, जयतु भारतम्।